सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। आसीत् पुरा इक्ष्वाकुकुले पुरञ्जयनामकः कश्चन राजा। सः महायोधः इति त्रैलोक्ये प्रथितः। कदाचित् देवानाम् असुराणां च मिथः सङ्घर्षः सञ्जातः। देवेन्द्रः पुरञ्जयम् उपगम्य साहाय्यम् अयाचत। पुरञ्जयः अवदत्, हे इन्द्र, मया तु साहाय्यं दीयते, परन्तु भवान् वृषभरूपेण मम वाहनं भवेत् इति। एतत् श्रुत्वा इन्द्रः वृषभत्वस्य अङ्गीकारः अपमानकरः इति चिन्तयन् क्रुद्धः सन् विष्णुम् उपसर्प्य पुरञ्जयस्य वचनम् अकथयत्। विना निर्बन्धेन मम सहायं कर्तुं पुरञ्जयं भवान् प्रेरयतु इति प्रार्थितवान् च। तदा विष्णुः हसित्वा अवदत्, लोककल्याणं साधनीयं चेत् भवान् अङ्गीकरोतु पुरञ्जयस्य वचनं। तत्र को वा दोषः? मया लोककल्याणार्थं किं किं न कृतं? मत्स्य कूर्म वराहादीन् अनेकान् अवतारान् अहं कृतवान् खलु? एतादृशं मम अपमानाय इति कदाचिदपि न चिन्तितं मया। अतः चिन्तां विना लोकहिताय वृषभरूपेण पुरञ्जयस्य वाहनं भवतु भवान् इति। भगवतः वचनानि श्रुत्वा इन्द्रः लज्जाम् अनुभूतवान्। ततः सः पुरञ्जयस्य वृषभवाहनं भूत्वा युद्धाय सन्नद्धः जातः। युद्धे वृषभस्य ककुदि एव उपविश्य असुराः पराजिताः पुरञ्जयेन। तस्मात् कारणात् तस्य नाम काकुत्स्थः इति प्रसिद्धम् अभवत्। तस्य वंशः अपि काकुत्स्थवंशः इति ख्यातिम् अवाप्नोत्। लोककल्याणाय कृतं कार्यं कदापि लघुत्वं न याति।